రాధే కృష్ణ నేను లలిత కుమారి గారు రాధే కృష్ణ. రాధే కృష్ణ మేడం. నా పేరు లలిత కుమారి. నేను అస్మిన్ పరాత్మన్ 5.0 బ్యాచ్ నుండి శ్రీమతి మద్ది జానకి శ్రీమతి మద్ది గాయత్రి గారి దగ్గర నారాయణ్యం నేర్చుకుంటున్నాను. మా గ్రూప్ పేరు హైగ్రీవ. గ్రూప్ టీచర్స్ రూపలావణ్య గారు, సునీత లక్ష్మి గారు. ఈ రోజు 24వ దశకం 25వ దశకం మెమరైజ్ చేశాను చెప్తున్నాను. हिरण्याक्षे पौत्रि प्रवरवपुषा देवभवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुः अमराराति सदसि प्रतिज्ञामातेने तव किल वदार्थं मधुरिपो विद विधातारं घोरं सकलु तपसि त्वानचिरतः पुरः कुर्वन् सुरनरमृगाधैर्यनिधनं वरं लब्ध्वा दृप्ता जगदिह भवन्नायकमिदं परीक्षुन्दन्निन्द्रादहरत दिवं त्वामगनयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहु बहिर्दृष्टिर्दन्तर्रदितहृदये सूक्ष्मवपुषा न धन्नुच्छैः तत्राप्यखिल भुवनान्ते च मृगयन् धिया यातं मत्वा सकलु तपसि त्वानचिरतः ततोष प्रह्लादः समजनिसुतो गर्भवसतो मुनेर्वीणापानेः अधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः स स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद पदमोदाहरणताम् सुरारीणां हास्यं तव चरण दास्यं निजसुते सदृष्ट्वा दुष्टात्मा गुरुविरसि शिक्षाच्चिरममुम् गुरु प्रोक्तो चासो इदमिदम् अभद्राय दृढमिति अपाकुर्वन् सर्वम् भवत् अपाकुर्वन् सर्वन् भक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परपृष्ठे ततनये भवद्भक्तिं वर्यामभिगदति पर्याकुलत्रुतिः गुरुभ्यो रोषित्वा सहजमतिरस्येतभिवदन् वधोपायान्मस्मिन् व्यतनुता भवत्पादशरणे शशूलैराविद्धः सुबहुमतितो दिग्गजगणैः महासर्पर्दष्टोऽपि अनशनगराहारविदुतः गिरीन्द्रावक्षुप्तोऽपि अहः परमात्मन्नै विभो त्वयि न्यस्तत्मत्वात् किमपि न निपीडामवभज ततः शङ्काविष्टः स पुनरति दुष्टोऽस्य जनको गुरुत्या तद्गेहे किल वरुणपाशैस्तमरुणत गुरुश्च सान्निध्ये स पुरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत पिता शृण्वन् बालप्रखरमखिलं त्वस्तुतिपरं वृषान्धप्राहैनं कुलहतकस्ते बलमिति
बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एवात्रैलोक्यं सकलमिति धीरोऽयमगदे अरे क्वासौ कासौ सकल जगदात्मा हरिरिति प्रबिन्ते स्म स्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णो नैव वदितुमीशोऽस्मि सहसा विस्फुरा कृपात्मन् विश्वात्मन् पवनपुरवासी मृडय माम् स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णो समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवा भूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषी महासंरम्भिनि स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फुज्जद्धवलोग्ररोम विकशद्वर्ष्मा समाजृम्भताः तप्तस्वर्ण सवर्ण घूर्णदतिरूक्षाक्षं सटाकेशर प्रोत्कम्प प्रणिकुम्भिताम्बरमहो जीयातवेदं वपुः व्याप्त महादरी सखमुखं खड्गोग्रवल्गन् महाजिह्वा निर्गम दृश्यमान सुमहादंष्ट्रायुगोडामरम् उत्सर्पद्वलिभंग भीषण हनुम ह्रस्वस्तवीयस्थरग्रीवं पीवरदोत्सतोद्धतनख क्रूरां सुदूरोल्बणम् व्योमुल्लङ्घि घनाघनोपमघन प्रध्वान निर्धावित स्पर्धालु प्रकरम् नमामि भवतः तन्नारसिंहं वपुः नूनं विष्णुरयं निहन्यम्युमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तमधृताः दोर्भ्यां पृथिव्याममुम् वीरो निर्गलितोत्तखड्गफलकौ गृह्णन् विचित्रश्रमान् व्यारुण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो भ्राम्यन्तं दितिजादमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारे थोर्युगे निपात्य नखरान् युत्थाय वक्षो भुवि निर्बिन्दन्नदिगर्भ निर्भरगलद्रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्ममध्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलिं चाघाद्यमाने त्वयि भ्राम्यद्भूमि विकम्पिताम्बुधिकुलं व्यालोलशैलोत्करम् प्रोत्सर्पत्कचरं चराचरमहो दुस्तामवस्थां दधो तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वां मध्ये सभमिद्धरोषमुषितं दुर्वारगुर्वारवम् त्वां मध्ये अभ्येतुं न शशाक कोऽपि भुवने धूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषत
भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभारकुलः शान्तस्त्वं करमस्य मूर्धि समधाः स्तोत्रैरथोद्धायतः तस्या कामधियोऽपि ते मिथवरं लोकाय चानुग्रहम् एवं नाटितरौद्रचेष्टित विभो श्रीतापनीयाभिधसृत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्तशुद्धकृते तत्ताद्धृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वमयात् पाहि माम् प्रह्लादप्रिय हे मरुत्पुरपते सर्वमयात् पाहि माम् प्रह्लादप्रिय हे मरुत्पुरपते सर्वमयात् पाहि माम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम् श्रीकृष्णाय परब्रह्मणे नमः अखिल गुरो भगवन् नमस्ते రాధే కృష్ణ అమ్మ. राधे कृष्ण చక్కగా వెరీ నైస్ అండి. ఇష్టదేవత అనుగ్రహ ప్రసాద సిద్ధిరస్తు అమ్మ. సకల మనోభీష్ట సిద్ధిరస్తు. రాధే కృష్ణ. थैंक यू मैडम రాధే కృష్ణ అమ్మ. राधे कृष्ण అమ్మ అందరూ విష్ చేయండి. ఎస్ అండి లలిత కుమార్ గారు బాగా Thank you, చెప్పారండి కుమారి గారు. थैंक यू లలిత मैडम గారు బాగా చెప్పారండి లలిత కుమారి గారు. కష్టపడ్డాను కానీ సక్సెస్ అయ్యాను. కంగ్రాచులేషన్స్ అమ్మా. బాగా చెప్పారు లలిత కుమారి గారు. కొంచెం కాదు, బాగా కష్టపడితేనే. ఓకే మేడం, మీరే మాకు ఇన్స్పిరేషన్. చెప్పారు లలిత చక్కగా కుమారి గారు. చెప్పారమ్మ. థ్యాంక్ యూ మేడం. రాధే కృష్ణ అమ్మ. రాధే కృష్ణ. రాధే